श्रुतयवूचुः जय जय जह्यजाम् अजितदोषगृभीतगुणाम् त्वमसि यदात्मना समवरुद्धसमस्तभगः अगजगदोकसामखिलशक्त्यवबोधखते क्वचिदजयात्मना च चरतोऽनुचरेन्निगमः बृहदुपलब्धमेतदवयन्त्यवशेषतया यत उदयास्तमयौ विकृतेर्मृदि वा विकृतात् अत ऋषयो दधुस्त्वयि मनोवचनाचरितम् कथमयथा भवन्ति भुवि दत्तपदानि नृणाम् इति तव सूरयस्त्र्यधिपतेऽखिललोकमल क्षपणकथामृताब्धिम् अवगाह्य तपांसि जहुः किमुत पुनः स्वधाम विधुताशयकालगुणाः परम भजन्ति ये पदमजस्रसुखानुभवम् धृतयैव श्वसन्त्यसुभृतो यदि तेऽनुविधा महदहमादयोऽण्डमसृजन् यदनुग्रहतः पुरुषविधोऽन्वयोऽत्र चरमोन्नमयादिषु यः सदसतः परम् त्वमथ यदेष्ववशेषमृतम् उदरमुपासते यऋषिवर्त्मसु कूर्पदृशः परिसरपद्धतिम् हृदयमारुणयोदहरम् तत उदगादनन्त तव धाम शिरः परमम् पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे स्वकृतविचित्रयोनिषु विशन्निव हेतुतया तरतमतश्चकास्य नलवत्स्वकृतानुकृतिः अथ वितता स्वमूष्वविततम् तव धाम समम् विरजदियोऽन्वयन्त्यभिविपण्यवयेकरसम् स्वकृतपुरेष्वमीषु अबहिरन्तरसंवरणम् तव पुरुषम् वदन्त्यखिलशक्तिधृतोऽंशकृतम् इति नृगतिम् विविच्य कवयो निगमावपनम् भवत उपासतेऽङ्घ्रिमभवम् भुवि विश्वसिताः दुरवगमात्मतत्त्वनिगमाय तवात्ततनोः चरितमहामृताब्धिपरिवर्तपरिश्रमणाः न परिलशन्ति केचिदपवर्गमपीश्वरते चरणसरोजहंसकुलसङ्गविसृष्टगृहाः त्वदनुपथम् कुलायम् इदम् आत्मसुहृत्प्रियवत् चरति तथोन्मुखे त्वयि हिते प्रिय आत्मनि च न बत रमन्त्यहो असदुपासनयात्महनो यदनुशया भ्रमन्त्युरुभये कुशरीरभृतः निभृतमरुन्मनोक्ष दृढयोगयुजो हृदि यन्मुनय उपासते तदरयोऽपि ययुस्मरणात् स्त्रिय उरगेन्द्र भोग भुजदण्ड विषक्तधियो वयमपि ते समदृशोऽङ्घ्रिसरोजसुधाः कैहनुवेद बतावर जन्मलयोऽग्रसरम् यत उदगादृशिर्यमनुदेवगणा उभये तर्हि न सन्न चासदुभयम् न च कालजवः किमपि न तत्र शास्त्रमवकृष्य शयीत यदा जनिमसतः सतो मृतिम् उतात्मनि ये च विधाम् विपणमृतम् स्मरन्त्युपदिशन्ति त आरुपितैः त्रिगुणमयः पुमानिति विधाय दबोधकृता त्वयि न ततः परत्र स भवेदवबोधरसे सदिव मनस्त्रिवृत्त्वयि विभात्य सदा मनुजात् सदभिमृशन्त्यशेषमिदमात्मतयात्मविदः न हि विकृतिम् त्यजन्ति कनकस्य तदात्मतया स्वकृतमनुप्रविष्टम् इदमात्मतया वसितम् तव परिये चरन्त्यखिलसत्त्वनिकेततया
तवुत पदाक्रमन्त्यविगणय्य शिरो निर्वृतेः परिवयसे पशूनिव गिरा विबुधानपि तान् स्त्वयि कृतसौहृदाः खलु पुनन्ति न ये विमुखाः त्वमकरणस्वराड् अखिलकारकशक्तिधरः तव बलिमुद्वहन्ति समदन्त्यजया निमिषाः वर्षभुजोऽखिलक्षितिपतेरिव विश्वसृजो विदधति यत्र ये त्वधिकृता भवतश्चकिताः स्थिरचरजातयस्युरजयोत्थनिमित्तयुजो विहरवुदीक्षया यदि परस्य विमुक्त ततः न हि परमस्य कश्चिदपरो न परश्च भवेत् वियतैवापदस्य तव शून्यतुलाम् दधतः अपरिमिता ध्रुवास्तनुभृतो यदि सर्वगताः तर्हि न शास्यतेति नियमो ध्रुवनेतरथा अजनिजयन्मयम् तदविमुच्य नियन्तृ भवेत् सममनुजानताम् यदमतम् मतदुष्टतया न घटत उद्भवः प्रकृतिपूरुषयोरजयोः उभययुजा भवन्त्यसुभृतो जलबुद्बुदवत् त्वयि तयि मे ततो विविधनामगुणैः परमे सरितैवार्णवे मधुनिलिल्युरशेषरसाः दृशु तव मायया भ्रमम् अमीष्ववगत्य भृशम् त्वयि सुधियो भवे दधति भावमनुप्रभवम् कथमनुवर्तताम् भवभयम् तव यद्भ्रुकुटिः सृजति मुहुस्तृणेमिरभवच्चरणेषु भयम् विजितहृषीकवायुभिरदान्तमनस्तुरगम् यैह यतन्ति यन्तुम् अतिलोलमुपायखिदः व्यसनशतान्विताः समवहाय गुरोश्चरणम् वणिजैवाजसन्त्यकृतकर्णधरा जलधौ स्वजनसुतात्मदारधनधामधरासुरथैः त्वयि सति किम् नृणाम् श्रयतात्मनि सर्वरसे इति सदजानताम् मिथुनतो रतये चरताम् सुखयति कोन्विघस्व विघते स्वनिरस्तभगे भुवि पुरुपुण्यतीर्थसदनानि ऋषयो विमदाः तवुत भवत्पदाम्बुजहृदोघविदङ्घ्रिजलाः दधति सकृन्मनस्त्वयि आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथान् सत इदमुत्थितम् सदिति चेन्ननु तर्कहतम् व्यभिचरति क्व च मृषा न तथोभययुक् व्यवहृतये विकल्पयिषितोऽन्धपरम्परया भ्रमयति भारती तवुरुवृत्तिभिरुक्थजडान् न यदिदमग्र आसन भविष्यदतो निधनात् अनुमितमन्तरा त्वयि विभाति मृषैकरसे अत उपमीयते द्रविणजातिविकल्पपथैः विथतमनोविलासमृतमित्यवयन्त्यबुधाः स यदजया त्वजामनुशयीत गुणांश्च जुषन् भजति सरूपताम् तदनु मृत्युमपेत भगः त्वमुत जहासि तामहिरिव त्वचमात्तभगो महसि महीयसेष्टगुणिते अपरिमेय भगः यदि न समुद्धरन्ति यतयो हृदि कामजटा दुरधिगमो सताम् हृदि गतो स्मृतकण्ठमणिः असुतृपयोगिनाम् उभयतोऽप्यसुखम् भगवन् अनपगतान्तकाद् अनधिरूढपदाद्भवतः त्वदवगमीन वेत्ति भवत् उत्थ शुभाशुभयोः
गुणविगुणान्वयांस्तर्हि देहभृतां च गिरः अनुयुगमन्वहं सगुणगीतपरम्परया श्रवणभृतो यतस्त्वमपवर्गगतिर्मनुजैः द्युपतय एव तेन ययुरन्तमनन्ततया त्वमपि यदन्तराण्डनिचयाननुसावरणाः खैवरजांसि वान्ति वयसा सह यच्छ्रुतयः त्वयि फलन्त्यतन्निरसनेन भवन्निधना।